नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भासनाटकस्य दशमभागस्य विषये आलोचनां करिष्यामः। एतस्य दशमभागस्य नाटकस्य नाम भवति दूतवाक्यं भासः। तर्हि अयान्तु विषयारम्भं विधास्यामः। दूतवाक्यम् एकं रूपकम् अथवा नाटकम् अथवा दृश्यकाव्यं भवति। दूतवाक्यं नाटकं भासः रचयामास। दूतवाक्यनाटके एकांकः विद्यते। दूतवाक्ये श्रीकृष्ण पांडवानां दूतत्वकरणकथा वर्णिता अस्ति। इत्युक्ते दूतवाक्ये श्रीकृष्ण एव दूतत्वम् अकरोत्। स एव श्रीकृष्णः दूतत्वेन अगच्छत्। दूतवाक्ये दूतः श्रीकृष्णः अस्ति। दूतवाक्ये नायकः श्रीकृष्णः विद्यते। दूतवाक्ये अंगीरसः शान्तरसः वर्तते, परन्तु केषांचन ऐतिहासिकानां मते वीररसः विद्यते इति, परन्तु अत्र शान्तरसः एव प्रधानरसः भवति। दूतवाक्ये पाञ्चालीरीतिः मुख्या भवति। दूतवाक्ये नाटके सात्वत्यारभटी वृत्ति द्वे मुख्ये भवतः। दूतवाक्ये ओजो गुणः प्रधानः वर्तते। अद्य एतावत् पर्यन्तं दशमभागस्य विषये वयं ज्ञातवन्तः। श्वः एकादशभागस्य विषये वयं ज्ञास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।